Recording in progress. ॐ वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ॐ या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसारपरमामाद्यां जगद्व्यापिनीं वीणापुस्तकधारिणी मम यदां जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां च दधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मा आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देऽहं गामश्वं पुरुषाणाम्। अश्वपूर्वां रथं मध्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपह्वये श्रीरमां देवीरजुषतां। कांशोष्मितां हिरण्यप्राकारां मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम्। तां पद्मनीमीं शरणं प्रपद्ये अलक्ष्मीरमे नश्यतां त्वं वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तो या अन्तरायाश्च बाह्या अलक्ष्मी। उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुत्पिपाशामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीशनीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम्। मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रियश्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दमो श्रियं वाशय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्कलितवस मे गृहे नीच देवीं मातरं श्रियं वाशय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह। आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं। सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। तां मा आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वा विन्देऽहं पुरुषानहम्। यः शुचि प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तं पञ्चदशरथं च श्रीकामः सततं जपेत्। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिग्वं सर्वतः स्पृष्ट्वा तिष्ठदशाङ्गुलम्। पुरुष एवेदग्वं शरवयम् उतामृतत्वशेषानुयनातिरोहति। एतातो ध्यायांश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादामृतं दिवे। त्रिपादूर्ध्व उदयत् पुरुषः पादोऽस्येहा भवत् पुनः ततो विश्वं व्यक्रामत्शासनानसनेऽभि। ततो विराज जायत विराजो अधिपुरुषः स्वजातो अतिरिच्यत पश्चाद्भूमिमतो पुरः। तस्मात् यज्ञात् सर्वहुत संवृतं प्रसदाजयं पशुंस्तां चक्रे वायव्या नारण्याग्रम्याश्चये। तस्मात् यज्ञात् सर्वहुतः ऋचः सामानि जगिरे छन्दाग्वंसि जगिरे। तस्मात् यजुः तस्मात् जायत तस्मादश्वा अजायन्त ये केचो भयादत गावो हजगिरे। तस्मात् तस्मात् जाता अजावया। तं यज्ञं वरहसि प्रोक्षण पुरुषं जातमग्नतः तेन देवा अयजन्त साध्या हर्षयस्ते। यत पुरुषं व्यतधो कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरोपादा उच्येते। ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः उरु तदस्य यद्वैश्यः पद्भ्यां पुत्रो अजायत। चन्द्रमा मनसो जातश्चक्षो सूर्यो अजायत। श्रोत्रार्धवायुश्च प्राणाश्च मुखादग्निरजायत। नाभ्यासीदन्तरिक्षगं श्रेष्णो द्योशमवर्तत। पद्भ्यां भूमिर्दृशः श्रोत्रार्थथा लोकान् अकल्पयन्। यत पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्मैद्मः शरद्ववे। सप्तस्यासन परि सप्तः समिधः कृता देवाय तन्वाना अवघ्नन् पुरुषं पशुम्। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन तेहनं महिमानो स्वचन्त यत्र पूर्वे साध्याशन्ति देवा। ॐ हरि ओम तत्सत्। हरि ओम तत्सत्। महामंत्र है ये जपा करे जपा करे। महामंत्र है ये जपा करे जपा करे। हरि ओम तत्सत्। हरि ओम तत्सत्। महामंत्र है ये। जपा कर जपा कर। हरि ओम तत् सत, हरि ओम तत् सत। कहो हिमाचल कुमारी ने शिव जी से पूछा, हिमाचल कुमारी ने शिव जी से पूछा, कहो कौन सा मंत्र कल्याणकारी। उमा से कहा शिव ने तत्क्षण दया कर, उमा से कहा शिव ने तत्क्षण दया कर, महामंत्र है एक कल्याणकारी, महामंत्र है एक कल्याणकारी। हरि ओम तत् सत, हरि ओम तत् सत, हरि ओम तत् सत, हरि ओम तत् सत। महामंत्र है ये जपा कर जपा कर। हरि ओम तत् सत, हरि ओम तत् सत। दुष्टों ने लोहे का खंभा रचा था, तो प्रहलाद निर्दोष क्यों फिर बचा था। की थी विनय एक स्वर से जो उसने। हरि ओम तत् सत, हरि ओम तत् सत, हरि ओम तत् सत, हरि ओम तत् सत। महामंत्र है ये जपा कर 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 जपा कर। लगी आग लंका में हलचल मची थी, लगी आग लंका में हलचल मची थी, विभीषण की कुटिया फिर कैसे बची थी। लिखा था यही नाम कुटिया पे उनकी, लिखा था यही नाम कुटिया पे उनकी। हरि ओम तत् सत, हरि ओम तत् सत, हरि ओम तत् सत, हरि ओम तत् सत। कहो नाथ सबरी के घर थे क्यों आए, जो आए तो क्यों बेर जूठे थे खाए। कहो नाथ सबरी के घर थे क्यों आए, जो आए तो क्यों बेर जूठे थे खाए। अधर पर यही था, हृदय में यही था, हरि ओम तत् सत, हरि ओम तत् सत। महामंत्र है ये जपा करे जपा करे, महामंत्र है ये जपा करे जपा करे। सभा में खड़ी द्रौपदी रो रही थी, सभा में खड़ी द्रौपदी रो रही थी, वो रो रो के आंसू से मुंह धो रही थी। पुकारा था उसने यही नाम दिल से, पुकारा था उसने यही नाम दिल से। हरि ओम तत् सत, हरि ओम तत् सत, हरि ओम तत् सत् हरि ओम तत् सत् हरि ओम तत् सत् हरि ओम तत् सत्। महामंत्र है ये जपा करे जपा करे। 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 Recording.